नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयम् आश्चर्यचूडामणि इति नाटकस्य 34 भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। आश्चर्यचूडामणिः कीदृशं काव्यं भवति? दृश्यकाव्यम्। आश्चर्यचूडामणि नाटकस्य रचयिता कः? शक्तिभद्रः। शक्तिभद्रः कः? शंकराचार्य शिष्येषु अन्यतम शिष्यः। आश्चर्यचूडामणि नाटके कति अंकाः सन्ति? 7 अंकाः। आश्चर्यचूडामणि नाटके अंगीरसः कः? अद्भुतरसः। किमर्थम् अस्य नाटकस्य नाम आश्चर्यचूडामणि इति अभवत्? आश्रमवासी प्रदत्त रत्न सहाय्येन राम एव राक्षस प्रयुक्तम् आयातः स्वं रक्षितुं प्रभवति इत्यस्मात् कारणात् अस्य नाटकस्य नाम आश्चर्यचूडामणिः इति अभवत्। शक्तिभद्रस्य समयः कः? 765 विक्रमाब्दमभितः। शक्तिभद्रस्य आश्चर्यचूडामणिम् अतिरिच्य इतोपि किं नाटकं वर्तते? उन्मादवासवदत्तम्। शक्तिभद्रस्य उन्मादवासवदत्तम् इति नाटकम् आसीत् इति कस्मात् ज्ञायते? आश्चर्यचूडामणि ग्रंथ प्रस्तावनायाः ज्ञायते। अद्य एतावत् पर्यन्तं 34 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 35 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।